नमो नमः। सुप्रभातं। भवतां सर्वेषां स्वागतं। मङ्गलेन आरम्भः। ॐ ब्रह्मा रुद्रकुमारः हरिवर्णयमाः वह्निरिन्द्रकुबेरः चन्द्रादित्यौ सरस्वत्युदधियुगनगाः वायुरुर्विभुजङ्गाः सिद्धानद्योऽश्विनौ श्रीः दितिरदितिसुताः मातरश्चण्डिकाद्याः वेदास्तीर्थानि यज्ञाः गणवसुमनयः पान्तु नित्यं ग्रहाश्च मनवे वाचस्पतये शुक्राय पराशराय ससुताय चाणक्याय च विदुषे नमोऽस्तु नयशास्त्रकर्तृभ्यः। सकलार्थशास्त्रसारं जगति समालोक्य विष्णुशर्मेदं तन्त्रैः पञ्चभिः एतत् सुमनोहरं शास्त्रम्। स्वागतं भवतां सर्वेषाम्। इदानीं दृश्यते वा? आं महोदय। अस्तु, धन्यवादः। इदानीं गतवर्गे वयं दानं, भोगः, नाशः, तिस्रः गतयः भवन्ति धनस्य इति दृष्टवन्तः वयं गतवर्गे। एतत् यो न ददाति इत्युक्ते यो न दानं करोति, यो न ददाति, न भुङ्क्ते, न अनुभवति धनं, तस्य तृतीया गतिः भवति इति श्रुतवन्तः वयम्। इत्युक्ते प्रथमा गतिः दानं, द्वितीया गतिः भोगः, तृतीया गतिः नाशः इति गतयः तिस्रः इति उक्तं किल अत्र। तिस्रः गतयः। एवं न ददाति न अनुभवति चेत् तत्र किं भवति, क्रमशः नाशः एव भवति इति। इदानीं वित्तस्य विषये मन्तरकः वदति एतत् सर्वं। पूर्वं हिरण्यकः किं वदति, वित्तस्य आर्जनमेव मुख्यं, धनार्जनं जीवने अतिमुख्यम् इति वदति। उभयमपि स्थापयति किल अस्माकं विष्णुशर्मा, विरुद्धम् उभयमपि स्थापयति किल, बोधयति अस्मान्। एवं इदानीं मन्तरकः वदति इदानीं कथं धनस्य आवश्यकमेव नास्ति जीवने इति वदति। वित्तस्य तादृशं वदति। एवं ज्ञानम् अस्माकं बोधः भवति अत्र। इत्युक्ते उभयमपि वदति इति अर्थः अस्ति। इदानीम् अग्रे एवम् उक्त्वा एवं ज्ञात्वा विवेकेन न स्थित्यर्थं वित्तोपार्जनं कर्तव्यम् इति वदति। इत्युक्ते केवलं केवलं तत्र स्थितं धनं स्थितं भवतु सम्यक् इति स्थित्यर्थं न भवतु वित्तोपार्जनं कर्तव्यम् इति उक्त्वा, यतः दुःखाय तत् अतीव दुःखाय भवति इति वदति मन्तरकः। हिरण्यकं लघुपतनकम् उभौ अपि तत्र भवति मन्तरकस्य समीपे। अग्रे सुभाषितं वदति एषः मन्तरकः, धनादिकेषु विद्यन्ते ये अत्र मूर्खाः सुखाशयाः तप्तग्रीष्मेण सेवन्ते शैत्यर्थं ते हुताशनम् इति पुनः वदति। नाम यत्र धनादिकेषु विद्यन्ते धनमेव मुख्यम् इति ते केचन भवन्ति किल मूर्खाः सुखाशयाः, ते मन्यन्ते यत्र धनमेव भवति तत्र एव मम सुखस्य निधनं स्थानम्, आशयः इत्युक्ते तत्र एव मम आश्रयः, तदेव मूलं, मम सुखस्य मूलं धनमेव इति केचन मूर्खाः तथा चिन्तयन्ति इति सुभाषितम् एतत्। धनादिकेषु एव विद्यन्ते ये अत्र मूर्खाः सुखाशयाः, कथं तेषां जीवनं चेत् अत्र वदति तप्तग्रीष्मेण, इत्युक्ते ग्रीष्मेण तप्तः भवति चेत्, ग्रीष्मकाले वा अथवा कुत्रचित् ग्रीष्ममस्ति चेत् तप्तः भवति चेत् जनः, तदा यदा तप्तः भवति जनः जीवः, तदा किं करोति, कुत्र गच्छामि शैत्यर्थम् इति चिन्तयति। शैत्यर्थं किं करोमि इति चिन्तयति किल। परन्तु शैत्यर्थं पुनः अग्निमेव सेवते चेत् तत्र
तप्तनिवारणं भवति वा? न भवति किल। तादृशमूर्खाः ते इति वदति। इत्युक्ते शैत्यार्थं शैत्यार्थं पुनः ते हुताशनम् अग्निमेव सेवन्ते, परन्तु ते न जानन्ति। तप्तग्रीष्मेण पुनः अग्निमेव इत्युक्ते तत्र उपशमनं न भवति इति अर्थः अस्ति। इत्युक्ते शैत्यार्थम् उपशमनं किमपि न भवति, पुनरेव धनं तत्र सुखं भवति इति चेत् यावत् धनं त्यज्यते तत्रैव सुखम् इति अर्थः अस्ति अत्र। इत्युक्ते एवं धनादिकेषु विद्यन्ते यत्र मूर्खाः सुखाशयाः तप्तग्रीष्मेण शैत्यार्थं पुनः ते अग्निमेव सेवन्ते, तादृश ते मूर्खाः इति एकं सुभाषितमस्ति। अग्रे अग्रे अस्ति एतदपि अन्यत् सुभाषितम् इदानीं। इत्युक्ते धनस्य धन धनमेव मुख्यं सुखार्थम् इति न मन्तव्यम् इति अर्थ उद्दिश्य पुनः एवं वदन्ति, सर्पाः अपि भवन्ति किल, पवनं ते पिबन्ति। पवनम् इत्युक्ते वायुः ते बहु बहु न कदाचित् कदाचित् खादन्ति, बहुवारम् इतस्ततः गच्छन्ति, सर्पन्ति, पवनं पिबन्ति, परन्तु ते अपि दुर्बलाः न, सम्यक् जीवन्ति, इतस्ततः गच्छन्ति, ते दुर्बलाः कदापि न, सम्यक् ते जीवन्ति इति उक्त्वा पुनः वदति, शुष्कैः तृणैः वनगजाः बलिनो भवन्ति। इत्युक्ते वने गजाः भवन्ति किल, ते शुष्कतृणं खादित्वा अपि बलिनः भवन्ति। इत्युक्ते तत्र अधिकं धनेन एव बलं भवति, धनं नास्ति चेत् जीवनं नास्ति इति किमपि नास्ति इति अर्थः अस्ति अत्र। पुनः कंदैः मूलैः कंदमूलैः फलैः मुनिवराः गमयन्ति कालं, ते व्यापयन्ति कालं। कथं? कंदैः मूलैः खादित्वा सम्यक् वेदान्तं पठित्वा अथवा शास्त्राणि पठित्वा ग्रन्थान् पठित्वा ते कालं यापयन्ति, गमयन्ति किल। अतः धनमेव मुख्यमिति न इति एव अत्र आशयः अस्ति सुभाषितस्य अपि। पुनः अग्रे वदति अत्र ग्रन्थकारः, सन्तोषः एषः भवति किल, अयं सन्तोषः भवति किल, पुरुषस्य परं निधानम्। इत्युक्ते परं धनं किमस्ति चेत् तृप्तिः, सन्तोषः यत् अन्तरङ्गे अस्ति तदेव परं धनम् इति सुभाषितम्। सर्पा पिबन्ति पवनं न च दुर्बलाः ते, सर्पा पिबन्ति पवनं न च दुर्बलाः ते, शुष्कै तृणै वनगजा बलिनो भवन्ति, शुष्कै तृणै वनगजा बलिनो भवन्ति, कंदै फलै मुनिवरा गमयन्ति कालं, सन्तोष एष पुरुषस्य परं निधानम्। अत्र से धनादिकेषु विद्यन्ते ये, धनादिकेषु विद्यन्ते यत्र मूर्खाः सुखाशयाः तप्तग्रीष्मेण सेवन्ते, शैत्यार्थं ते हुताशनम्। वक्तुम् इच्छन्ति वा भवन्तः एतत्? अस्तु, तर्हि अहं वदामि, अनुवदन्तु कृपया। धनादिकेषु विद्यन्ते यत्र मूर्खाः सुखाशयाः तप्तग्रीष्मेण सेवन्ते, शैत्यार्थं ते हुताशनम्। सर्पा पिबन्ति पवनं न च दुर्लभाः ते, शुष्कै तृणै वनगजा बलिनो भवन्ति, कंदैः फलैः मुनिवरा गमयन्ति कालं, सन्तोष एष पुरुषस्य परं निधानम्।
एवमुक्त्वा अग्रे मन्त्रकः वदति सन्तोषामृततृप्तानां यत् सुखं शान्तचेतसां कुतः तद्धनलुब्धानाम् इतश्च धावताम् इति वदति। इत्युक्ते ये जनाः भवन्ति, शान्तचेताः भवन्ति जनाः केचन। शान्तचेतसां तादृशजनानां तेषां सन्तोषम् एव अमृतमेव भवति। तेन अमृतेन तृप्ताः भवन्ति ते, तृप्तिम् अनुभवन्ति ते। एवं सन्तोषामृततृप्तानां जनानां येषां शान्तचित्तः भवति, शान्तचित्तानां, शान्तचेतसां तेषां यत् सुखं भवति तादृशसुखं धनलुब्धानां भवति वा? इत्युक्ते ते किं कुर्वन्ति? धनार्थम् इतः धावन्ति, ततः धावन्ति, इतश्च धावन्तः सन्ति किल ते। धावतां धनलुब्धानाम् इतश्च तेषां कुतः सुखम् इति वदति। कुतः सुखम् अस्ति वा सुखम् इति? इत्युक्ते तत्र तृप्तिः न भवति। यथा हुताशनम् अग्निरिव ग्रीष्मकाले पुनः पुनः अग्निः अधिकमेव भवति इति, सन्तापम् अधिकमेव भवति इति अस्ति। एवं सन्तोषामृततृप्तानां यत्सुखं शान्तचेतसां कुतस्तद्धनलुब्धानाम् इतश्च धावताम् इति। पुनः एतत् सम्पूर्णं पठित्वा पुनः वयं वदामः, एतत् पठामः श्लोकान् एकवारं सम्पूर्णं पठामः। पीयूषमिव सन्तोषं पिबतां निर्वृतिः परा दुःखं निरन्तरं पुंसाम् असन्तोषवतां पुनः इति। पीयूषमिव सन्तोषं पिबतां दुःखं निरन्तरं पुंसाम् असन्तोषवतां पुनः। इदानीं ये सन्तोषं न अनुभवन्ति असन्तोषवताम् इति, येषां जनानां सन्तोषामृततृप्तिः न भवति अन्तरङ्गे, तेषां जनानां पुंसाम् इत्युक्ते जीवानां असन्तोषवतां पुंसाम् असन्तोषवतां तेषां दुःखं निरन्तरं भवति इति वदति। परन्तु पीयूषम् इत्युक्ते अमृतं। पीयूषम् अमृतम् इव सन्तोषं ये पिबतां जनानां जीवानां तेषाम् आनन्दः निर्वृतिः इत्युक्ते इत्युक्ते शान्तचित्। इदानीं किमपि उद्वेगं न भवति मनसि, चञ्चलं न भवति। प्रशान्तचित्त निर्वृति इति परां सुखं, निर्वृतिः इत्युक्ते सुखमपि परं सुखं भवति तेषां। निर्वृतिः परा इत्युक्ते परं सुखं भवति। दुःखं तु निरन्तरं भवति पुंसाम् असन्तोषवतां पुनः इति एकं श्लोकम्। पुनः अग्रे निरोधात् चेतसः अक्षाणि निरुद्धा निरुद्धानि अखिलानि अपि आच्छादिते रवौ। एतत् बहु सुन्दरमस्ति तत् श्लोकम्। अहं तत् किञ्चित् टङ्कणं करोमि, एवं टङ्कणं करोमि, प्रकाशयामि तथा। अस्तु, अत्र अर्थः अस्ति चेतसः। चेतसः इत्युक्ते अस्माकम् अन्तरङ्गचित्तम्। अन्तरङ्गचित्तम् इत्युक्ते मनः। मनः इदानीं भगवद्गीतायामपि उक्तं किल, आत्मनः संयमेन्द्रियः मनः शमः दमः इति विवेकचूडामणि मध्ये अपि उक्तं किल, शमः दमः। तत्र किमस्ति, चेतसः निरोधात् इत्युक्ते मनसः वशात्। यस्य मनः वशे भवति, कथम् अभ्यासेन, निरोधात् चेतसः। चेतसः निरोधात् इत्युक्ते चित्तनिरोधम् इति अस्ति किल, योगा चित्तनिरोधः इति अस्ति किल, तत्र मनसः वशीकरणं यत्र भवति अभ्यासेन,
तत्र किं भवति, अक्षाणि इत्युक्ते इन्द्रियाणि, इत्युक्ते चक्षु इत्यादि अक्षाणि, यत्र मनः वशीकरणं भवति, मनसः वशीकरणं यः जनः करोति, तत्र इन्द्रियाणि अपि निरुद्धानि भवति इति वदति। प्रथमं भगवद्गीतायां किम् अस्ति, इन्द्रियाणि वशानि भवति चेत् सर्वं वशं भवति इति अत्र भवति। अत्र किं भवति, मनः यदि वशे भवति तर्हि इन्द्रियाणि सर्वाणि अपि निरुद्धानि अखिलानि अपि इति वदति। निरोधात् चेतसः अक्षाणि निरुद्धानि अखिलानि अपि भवति। कथं चेत् अत्र उपमानमस्ति, आच्छादिते रविः, रविः भवति, रविः आच्छादितः यदा भवति, कथं, मेघैः, मेघैः रविः सूर्यः आच्छादितः भवति यदा, यदा इत्युक्ते सति सप्तमी, आच्छादिते रवौ, रविः सप्तमी रवौ, आच्छादिते रवौ मेघैः, तदा स्युः किरणानि अपि आच्छन्नानि भवन्ति किल, यथा किरणानि अपि आच्छन्नानि भवन्ति, केवलं सूर्यः आच्छादितः भवति चेत् किरणानि अपि आच्छन्नानि भवन्ति किल, तथैव मनः वशीकरणम् आगच्छति चेत् तत्र इन्द्रियाणि अपि वशीकरणानि भवन्ति इति उपमानम् अत्र वदति। आच्छादिते रवौ मेघैः आच्छन्नाः स्युः गभस्तयः, गभस्तिः इत्युक्ते किरणं, गभस्तयः इत्युक्ते किरणानि, किरणानि अपि स्युः इत्युक्ते किरणमपि स्यात् आच्छादितम् इति, स्युः किरणानपि भवेयुः इति अर्थः। कथं, मेघैः आच्छन्नानि भवन्ति किरणानि अपि, यदि रविः आच्छादितः भवति मेघेन, मेघैः इति उपमानमस्ति। किञ्चित् सम्यक् अस्ति एतत्, इत्युक्ते मध्ये वेदान्तविषयमपि अस्ति अत्र। तत् निरोधात् चेतसः अक्षाणि, निरोधात् चेतसोक्षाणि निरुद्धान्यखिलान्यपि आच्छादिते रवौ मेघैः आच्छन्नाः स्युः गभस्तयः, आच्छादिते रवौ मेघैः, आच्छादिते रवौ मेघैः आच्छन्नाः स्युः गभस्तयः इति पुनः वक्ष्यामः, शीघ्रमेव वक्ष्यामि। कियत् पर्यन्तं पठामः, एतत् पर्यन्तं पठामः। वाञ्छा विच्छेदनम्, वाञ्छा विच्छेदनं प्राहुः स्वास्थ्यं शान्ताः महर्षयः, वाञ्छा निवर्तते न अर्थैः पिपासा इव अग्निसेवनैः इति अस्ति। इदानीम् अग्निसेवनः इत्युक्ते पिपासा अस्ति चेत्, यत्र पिपासा अस्ति चेत् तत्र अग्निसेवनेन पिपासा गच्छति वा इति प्रश्नः अस्ति। अग्निसेवनम् इत्युक्ते तत्र एवमपि भवितुमर्हति, इत्युक्ते मधु एतत् भवति किल, अस्माकं किं तत् किं भवति, आल्कहाल् इति भवति किल, संस्कृते किं किं भवति, पदं किमस्ति, मदिर, मधुरं, मद्यपानं, क्षम्यतां, मद्यपानम् इत्यादि अपि अग्निसेवनवत्। तत्र किं भवति, पिपासा न्यूनं भवति वा, निवर्तते वा यदि मद्यपानसेवने इति अर्थः अस्ति। तथैव अग्निसेवने इत्युक्ते अपि पिपासा न गच्छति। तथा तथा वाञ्छा अपि धनैः न गच्छति इति अस्ति। यथा पिपासा अग्निसेवनैः न गच्छति, न निवर्तते, पिपासा न निवर्तते अग्निसेवनै, तथैव वाञ्छा अपि धनैः न निवर्तते, इत्युक्ते अधिकमेव भवति इति अर्थः। यथा, अतः शान्ताः महर्षयः सुख अनुभविनः, इत्युक्ते वेद पारङ्गताः ज्ञानविषये, शास्त्रविषये महर्षयः शान्ताः, ते किं वदन्ति,
वाञ्छा विच्छेदनमेव सुखम् इति वदन्ति वाञ्छा विच्छेदनं प्राहुः स्वास्थ्यं वाञ्छा न निवर्तते धनैः इति बहु बहु सम्यक् अस्ति वाक्यम् इदं वाञ्छा न निवर्तते धनैः यथा पिपासा इव अग्निसेवनैः न निवर्तते तथा वाञ्छा न निवर्तते धनैः अतः वाञ्छा विच्छेदनं प्राहुः स्वास्थ्यं शान्ता महर्षयः अग्रे अनिन्द्यमपि निन्दन्ति स्तुवन्ति अस्तुवत् स्तुवन्ति अस्तुत्यम् उच्चकैः इत्युक्ते ये न स्तोतव्यं तान् उच्चस्वरेण स्तुवन्ति निन्दन्ति ये उत्तमजनाः भवन्ति ते तान् निन्दन्ति मर्त्याः जनाः स्वापतेयकृते इत्युक्ते वेल्त् एण्ड् प्रापर्टि धनं वा अधिकमधिकं भवनसङ्ग्रहणम् इत्यादि तत्र ते किं कुर्वन्ति किं नाम ते कुर्वन्ति बहुत कुर्वन्ति ते इत्युक्ते येषां निन्दा न करणीया येषां तत्र निन्दां कुर्वन्ति अनिन्द्यमपि निन्दन्ति येषां स्तवनं वा नामोल्लेखनं वा न कर्तव्यम् अस्तुत्यम् इत्युक्ते जनाः निन्दनीयाः भवन्ति तेषां स्तुतिमपि कुर्वन्ति एते मर्त्याः ये धनलुब्धाः स्वापतेयकृते इत्युक्ते धनसञ्चयार्थं वा अतीव एतत् सर्वं किं नाम ते एतत् बहु प्रसिद्धं वाक्यमस्ति वेल्त् एण्ड् प्रापर्टि अक्विजिशन् इत्युक्ते स्वापतेयकृते मर्त्याः किं नाम न कुर्वन्ति आश्चर्यम् एतत् जुलोके इति एतत् प्रसिद्धं वाक्यमस्ति एतत् अनिन्द्यमपि निन्दन्ति स्तुवन्ति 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 अस्तुत्यं स्तुवन्ति प्लस् अस्तुत्यं स्तुवन्त्यस्तुत्यम् उच्चकैः उच्चस्वरेण इति उच्चकैः किं नाम कुर्वन्ति धर्मार्थं यस्य वित्तेह तर्हि एतावत् पर्यन्तम् उक्त्वा पुनः अग्रे वयं गच्छामः कुतः आरभ्य सर्पाः पिबन्ति इति वयं कृतवन्तः किल इदानीम् इतः आरभ्य पठामः कृपया अनुवदन्तु कृपया इतः आरभ्य सन्तोषामृततृप्तानां यत् सुखं शान्तचेतसां यत्सुखं सुखं शान्तचेतसां शान्तचेतसां पुनः सन्तोषामृततृप्तानां सन्तोषामृततृप्तानां यत् सुखं शान्तचेतसां यत् सुखं सुखं शान्तचेतसां शान्तचेतसां कुतस्तद्धनलुब्धानां कुतस्तद्धनलुब्धानाम् इतश्चेतश्च धावताम् इतश्चेतश्च धावतां इतश्चेतश्चेदावतां पीयूषमिव सन्तोषं ईशं विषमिव सन्तोषं सन्तोषं पिबतां निर्वृतिः परा पिबतां पिबतां निवृत्तिः परा निवृत्तिपरा दुःखं निरन्तरं पुंसां दुःखं निरन्तरं निरन्तरं पुंसाम् पुंसाम् असन्तोषवतां पुनः असन्तोषवतां पुनः निरोधाच्चेतसः निरोधाच्चेतसोक्षाणि निरोधात् चेतसोक्षाणि निरोधाच्चेतसाक्षिणी निरुद्धान्यखिलान्यपि निरुद्ध्यान्यखिलान्यपि निरुद्धान्यखिलान्यपि आच्छादिते रवौ मेघैः आच्छादिते रवौ आच्छादितैरवमेघैः मेघैः आच्छन्नाः स्युगवस्तयः आच्छन्नाय छन्नाः सुगस्तयः स्युगर्भस्तयः वाञ्छाविच्छेदनं प्राहुः वाञ्छाविच्छेदनं प्राहुः वाञ्छाविच्छेदनप्रभो स्वास्यं शान्ता महर्षयः स्वास्थ्यं सत्यं शान्ता शान्तामहर्षयः महर्षयः वाञ्छा निवर्तते नार्तैः न निवर्तते नाथैः पिपासे वाग्निसेवनैः सेवाग्निसेवनैः सेवनैवनैः अनिन्द्यमपि निन्दन्ति
अनिन्द्यमपि नित्यमपि निन्दन्ति निन्दन्ति स्तुवन्तस्तुत्यमुच्चकैः स्तुवन्त्यस्तुत्यर्चकैः स्वापतेयकृते मर्त्याः स्वपतेय कृते पतेयकृते मर्त्याः किं किं नाम न कुर्वन्ति किं किं नाम न नाम कुर्वते स्वापतेयकृते मर्त्याः स्वपते कृते किं किं मर्त्याः नाम न कुर्वन्ति कुर्वते किं किं क्षम्यताम् नाम न कुर्वन्ति किं किं नाम न कुर्वते एवं पुनः अग्रे अपि सुभाषितानि सन्ति धर्मार्थं यस्य वित्तेह तस्यापि न शुभावः अत्र वित्तेह इत्युक्ते वित्तम् ईहते इत्युक्ते धनेच्छा इति अस्ति धनम् इच्छन्ति वित्तम् ईहते ईहते इत्युक्ते इच्छन्ति इच्छति इच्छति ईहते समानार्थक धातुरूप क्रियापदम् एवं धनेच्छा धर्मार्थं यस्य भवति केचन किं कुर्वन्ति अहं धनम् इच्छामि परन्तु धर्मार्थमेव इच्छामि इति केचन चिन्तयन्ति तथा तदपि नावश्यकमिति वदति एषः ग्रन्थकारः तस्यापि न शुभावः इति वदति इत्युक्ते यत्र धना वित्तानाम् इच्छा भवति तत्र शुभावः न भवति इत्येव भवति तत्र शुभं कदापि न आवहति इत्येव वदति इत्युक्ते he deletes the entire this is other side of the coin. Previously Hiranyaka he said how important money is in life, so both are good. So we have to, that's what Granthakara does, he gives us both sides of the coin, both sides of the knowledge. यतोहि अस्माकं जीवने कदाचित् धनम् आवश्यकं भवति कदाचित् धनस्य अग्रे सुखमेव आवश्यकं भवति एवम् अत्र वदति वित्तेह धनेच्छा धर्मार्थमेव यस्य धनेच्छा भवति तस्य जनस्यापि शुभावः न भवति इत्युक्ते वित्तेह शुभावः न भवति यथा पुनः वदति किं तत्र श्रेष्ठम् इति वदति प्रक्षालनात् पङ्कस्य इदानीं पङ्क अस्माकं पादं पङ्के स्थापयामश्चेत् तत्र शुच्यर्थं किं कुर्मः वयं प्रक्षालनं कुर्मः किल एषः वदति प्रक्षालनात् पङ्कस्य प्रक्षालनात् किं वरं पङ्कस्य दूरात् दर्शनं वरं किल इति वदति इत्युक्ते किमर्थं पङ्कमध्ये गच्छति इति वदति प्रक्षालनाद्धि पङ्कस्य दूरदर्शनमेव श्रेष्ठं किल अतः धर्मार्थं यस्य वित्तेह तस्यापि न शुभावः अतः प्रक्षालनाद्धि पङ्कस्य दूरात् अस्पर्शनं वरम् इति वदति इत्युक्ते दूरात् अस्पर्शनं क्षम्यताम् अस्पर्शनम् इति दूरात् पङ्कस्य अस्पर्शनमेव श्रेष्ठं पङ्कस्य स्पर्शनं कृत्वा प्रक्षालनं श्रेष्ठं वा अथवा दूरात् अस्पर्शनं पङ्कस्य वा श्रेष्ठं किं श्रेष्ठम् इति वदति अतः धर्मार्थं यस्य धनेच्छा भवति तस्यापि शुभं न आवहति प्रक्षालनाति पङ्कस्य दूरात् अस्पर्शनं वरम् इति एकम् अग्रे गच्छामि दानेन तुल्यः निधिः अस्ति नान्यः इदानीं दानं यः जनः दानं करोति तस्मात् अन्यः निधिः नास्ति इति वदति इत्युक्ते दानेन समानं तुल्यः इत्युक्ते समानः निधिः न अन्यः अस्ति इत्युक्ते उत्तमोत्तमं दानमेव उत्तमोत्तमं धनम् इति वदति निधिः इत्युक्ते तत्र धनस्य सञ्चयं दानमेव न धनस्य सञ्चयम् इति वदति दानेन तुल्यः निधिः नान्यः अस्ति इति दानेन तुल्यो निधिरस्ति नान्यः लोभाच्च नान्यः अस्ति रिपुः पृथिव्यां भूमौ पृथिव्यां पृथिवी अस्ति भूमौ अस्माकं लोके लोभात् अन्यः शत्रुः अस्ति वा नास्ति इति वदति
लोभात् च न अन्यः अस्ति शत्रुः, दानात् न अन्यः अस्ति निधिः इति वदति। लोभात् लोभेन तुल्यः शत्रुः नान्यः अस्ति, दानात् तुल्यः नान्यः निधिः नान्यः अस्ति इति पृथिव्यां। पुनः विभूषणं विभूषणं शीलसमं न च अन्यत्। शीलम् उत्तमगुणः यस्य अस्ति तत्रैव धनं, तत्रैव विभूषणम् इति वदति। इत्युक्ते साधुजनः, उत्तमजनः, पुनः दुष्टजनः अस्ति चेत् तत्र शीलमेव विभूषणं भवति किल। तत् सन्तोषतुल्यं धनम् अस्ति नान्यत्। एवम् उक्त्वा अग्रे वदति, सन्तोषतुल्यं धनं नान्यत् अस्ति, तृप्ति सन्तोषमेव धने च पुनः अन्तं न भवति, लोभस्य अन्तं न भवति, तादृशं न अस्माकम् इति उक्त्वा अग्रे वदति, सन्तोषतुल्यं धनं न अन्यत् अस्ति, सन्तोषतुल्यं धनम् अस्ति नान्यत् इति अस्ति। पुनः वदति पुनः अत्र दरिद्रमपि सम्यक् एव इति वदति अग्रिमश्लोके। इत्युक्ते दरिद्रमपि पूर्वमपि उक्तं किल, सर्पाः पिबन्ति पवनं वायुं, पुनः शुष्कैः तृणैः गजमपि बलवान् भवति गजः इति उक्तं किल पूर्वम्। इत्युक्ते दारिद्र्यमपि सम्यक् एव वदति, अग्रे वदति, सन्तोषमेव अतीव मुख्यम् इति वदति। अग्रे आश्चर्यमस्ति एतत् श्लोकमपि। दारिद्र्यस्य पराभूतिः यत् मान द्रविण अल्पता। भूतिः इत्युक्ते तत्रापि धनिकः एव, किमर्थं चेत् तत्र मान द्रविण अल्पता भवति। मान इत्युक्ते गर्वम्, अभिमानं, तादृश द्रविणम् अल्पता भवति। इत्युक्ते अभिमान निरङ्कारः भवति इति अर्थः अस्ति। यस्य मानम् अभिमानं तादृशधनम् अल्पं भवति तस्य निरहङ्कारः अधिकं भवति किल। अहङ्कारं स्वल्पं भवति परन्तु निरङ्कारम् अधिकं भवति। ततः पराभूतिः, तदेव पराभूतिः इति वदति। तदेव अधिकम् अधिकम् ऐश्वर्यं तदेव भवति। यतः यस्मात् कारणात्। पुनः उपमानम् अत्र भवन्तः जानन्ति, एषः कविः उपमाने सः कुशलः, एषः इत्युक्ते निपुणः। जरत् गवधनः, जरत् गवधनः इत्युक्ते शर्वः इत्युक्ते शिवः, शिवस्य वृषभः अस्ति किल। वृषभः इत्युक्ते किञ्चित् वृद्धः एव वृषभः किल, बहुकालात् तस्य समीपे अस्ति कालात्। जरत् इत्युक्ते वृद्धः, गवधनः इत्युक्ते वृषभः इत्युक्ते गवानां तत्र श्रेष्ठः किल वृषभः। जरत् गवधनः शर्वः इत्युक्ते वृषभः एव तस्य धनः। तस्य समीपे किम् अस्ति? किमपि नास्ति शिवस्य समीपे। एवं वृषभः अस्ति चेत् तदपि जरत् वृद्धः, तादृशशिवः, तथापि तस्य समीपे सः दरिद्रः एव इति अर्थः अस्ति शिवः, तथापि सः परमेश्वरः किल। जरत् गवधनः शर्वः तथापि परमेश्वरः। दारिद्र्यस्य पराभूतिः यत् मानद्रविणाल्पता, जरद्गवधनः शर्वः तथापि परमेश्वरः इति। अग्रे सकृत् अत्र सम्यक् अस्ति तदपि। इदानीं कन्दुकम् अस्ति। कन्दुकं वयं बाल्यकाले अपि क्रीडितवन्तः। कन्दुकं क्षिपामश्चेत् किं भवति? पुनः निवर्तते किल। भित्तौ क्षिपामश्चेत् पुनः निवर्तते, भूमौ एवं क्षिपामश्चेत् पुनः निवर्तते किल। परन्तु
तथैव मृत्तिका निर्मितं मृत्पिण्डं मृत्तिका निर्मितं यदि पतनं वयं कुर्मः पुनः आगच्छति वा तत् उपरि? नागच्छति किल? तदेव अत्र उपमानं वदति। उत्तमजनः मूर्खजनः कथं तेषां व्यवहारम् इत्युक्ते सकृत् कन्दुकपातेन पतति आर्यः पतन्नपि। उत्तमजनः शीलयुक्तः शीलसमः इत्युक्ते आर्यः पूज्यः कथं पतति चेत् जीवने कष्टानि भवन्ति एव सर्वेषां, सर्वे अपि पतन्ति जीवने कष्टम् अनुभवन्ति, परन्तु सकृत्ते पुनः उत्तिष्ठन्ति। सकृत् कन्दुकपातेन पतति आर्यः पतन्नपि तथा पतति। कथं? यथा कन्दुकं पतति। परन्तु तथा पतति मूर्खः तु कथं पतति? मूर्खस्तु कथं पतति? तथा पतति मूर्खस्तु मृत्पिण्डपतनं यथा। इत्युक्ते नाशः एव भवति तस्य, पुनः नाशात् पुनः बहिः आगन्तुं न शक्नोति इति। आश्चर्यं कथम् एषः बहुकालपूर्वं लिखितवान्, कथं तत् आश्चर्यम्। तर्हि वयं पठामि तत् एतावत् पर्यन्तं पठामि, भवन्तः अनुवदन्तु कृपया। एतत् सर्वं मन्त्रकः वदति। धर्मार्थं यस्य वित्तेह धर्मार्थं यस्य वित्तेह तस्यापि न शुभावः तस्यापि न शुभावः प्रक्षालनाद्धिपङ्कस्य प्रक्षालनादिपङ्कस्य दूरात् अस्पर्शनं वरम् दूरात् स्पर्शनं वरम् दानेन तुल्यो निधिरस्ति नान्यः दानेन तुल्यो निरस्ति नान्यः लोभाच्च नान्योऽस्ति रिपुः पृथिव्याम् लोभाश्चन्नान्यस्ति पृथिव्यां विभूषणं शीलसमं न चान्यत् विभूषणं शीलसमं न चान्यत् सन्तोषतुल्यं धनमस्ति नान्यत् सन्तोषतुल्यं धनमस्ति नान्यत् दारिद्र्यस्य परा भूतिः दारिद्र्यस्य परा भूतिः यन्मानद्रविणाल्पता यन्मानद्रविणाल्पता जरद्गवधनः शर्वः जरद्गवधनः शर्वः तथापि परमेश्वरः परमेश्वरः सकृत्कन्दुकपातेन सकृत्कन्दुकपातेन पतत्यार्यः पतन्नपि पतत्यार्यः पतन्नपि तथा पतति मूर्खस्तु तथा पतति मूर्खस्तु मृत्पिण्डपतनं यथा। मृत्पिण्डपतनं यथा। एवं ज्ञात्वा भद्र इत्युक्ते हिरण्यक, भद्र इत्युक्ते मित्रं हिरण्यकम् उद्दिश्य वदति मन्त्रकः। एवं ज्ञात्वा हिरण्यक त्वया सन्तोषः कार्यः। इदानीं हिरण्यक अतीव खिन्नः खेदः भवति किल, मम समीपे सर्वं धनं लुप्तमस्ति, इदानीं कथं जीवामि इति। दारिद्र्य पूर्वम् ऐश्वर्यमासीत्, इदानीं किमपि नास्ति समीपे इति। अतः त्वया सन्तोषः कार्यः इति मन्त्रकः एतावत् पर्यन्तं वदति। अग्रे कथायाः अग्रे भवन्तः जानन्ति मन्त्रकः वायसः लघुपतनकः काकः। वायसः इत्युक्ते काकः, लघुपतनकः, हिरण्यकः, त्रयः एते तत्र संवादं कुर्वन्ति, जल्पनं कुर्वन्ति। एषः काकः वदति, काकस्य नाम किं? लघुपतनकः किल। अत्रापि अहम् उट्टङ्कनं कृतवान् अत्र। किमर्थं चेत् कदाचित् वयं विस्मरामः, कः किं वदति, कः कं वदति इति विस्मरामः। अतः किञ्चित् अत्र प्रकाशितं कृतं मया पदं। मन्त्रकवचनं श्रुत्वा आकर्ण्य वायसः इत्युक्ते काकः लघुपतनकः वदति, किं वदति? भद्रमन्त्रकः, ओ भद्रहिरण्यकः, मन्त्रकः यत् एवं वदति इति वदति। इत्युक्ते हे हिरण्यक, भद्र मित्र,
यत् मन्तरकः वदति, यत् एवं मन्तरकः वदति तत् त्वया चित्ते कर्तव्यम्। बहु सुन्दरमस्ति तत् वाक्यम्। इत्युक्ते मनसि स्थापनीयम्। इदानीं वयमपि भगवद्गीतां पठितवन्तः। तत्रापि यदा भगवान् श्रीकृष्णः अर्जुनम् उद्दिश्य वदति तदा किं वदति? अवधारय इति वदति किल। एवम् अर्जुन अवधारय इति, उपधारय इति वदति किल। तत् किम् अस्ति, सप्तमाध्याये अपि अस्ति। अपरेयम् इस्तस्वन्यां प्रक्तिं मे परां विद्धिम् इति उपधारय अपि वदति, अवधारय इति वदति किल। भवन्तः स्मरन्ति तत्? किं किं वदति भगवान् तत्र? सप्तमाध्याये एवम् अत्र चित्ते कर्तव्यम् इत्युक्ते तादृशमेव अस्ति। चित्ते कर्तव्यम् इत्युक्ते एकं श्लोकम् अस्ति, एतद्योनीनि भूतानि सर्वाणि उपधारय इति वदति किल। तत् उपधारय इति। तथा अत्रापि एषः वदति एतत् सर्वम् अतीव अमूल्यम् एतत् वचनम् इतिवत् चित्ते कर्तव्यं। पुनः सन्तोषः कार्यः त्वया इत्युक्ते अत्र अस्माभिः सह सन्तोषेण जीवनं करोतु इत्यपि अर्थः अस्ति। चित्ते तथा कर्तव्यं, चिन्ता मास्तु इत्यपि अस्ति। इत्युक्ते सन्तोषेण जीवतु इत्यपि। बहुविधं मित्रलाभः किल एतत् सर्वं। मित्रमुद्दिश्य कथं वक्तव्यं तथा अत्र अस्ति। रामायणे एवं तस्य लक्ष्मणस्य माता सुमित्रा अपि एतादृशवचनमेव भवति। यथा मङ्गलं भवति मित्रस्य कौसल्यायाः, तादृशवचनं भवति। तत्रापि हिरण्यकस्य यत् उचितं भवति तदेव ते वदन्ति अत्र। पुनः एतत् सर्वं श्रुत्वा इदानीं क्वचित् वयं न धनस्य इच्छा न सम्यक् नास्ति इति तत् अप्रियम् अस्ति किल। बहुत्र एतत् अप्रियं वचनानि सन्ति, परन्तु सत्यम् अस्ति किल। भवन्तः पश्यन्ति एतत् सर्वं कथं दरिद्रस्य सुखम् इत्यपि अप्रियम् अस्ति किल। एतादृशवचनं सर्वम् अप्रियमेव अस्ति, परन्तु सत्यमपि अस्ति। अतः एतत् एकं प्रसिद्धं सुभाषितमस्ति। एतत् विदुरः अपि महाभारते वदति एतत् सुभाषितम्। एतदेव अस्ति, सुलभाः पुरुषा राजन्। एतत् प्रथमं विदुर एव वदति। अतः एव अत्र राजन् पदम् अत्र अस्ति। नो चेत् पञ्चतन्त्रे राजन् इति कथम् आगच्छति। साधु इदमुच्यते इति विदुरस्य वचनमेव एतत्। धृतराष्ट्रमुद्दिश्य वदति। तत्रापि क्रैसिस् भवति तस्यापि, यदा युधिष्ठिरस्य सन्देशम् आगच्छति। अस्तु, एतत् साधु इदमुच्यते इति लघुपतनकः वदति अत्र। सुलभाः पुरुषा राजन् सततं प्रियवादिनः। बहु सुलभाः ते पुरुषाः इत्युक्ते मनुष्याः। पुरुषाः इत्युक्ते मनुष्याः। सुलभाः ते इत्युक्ते बहुत्र वयं पश्यामः के ते प्रियवादिनः। ते प्रियं वदन्ति इत्युक्ते आह्लादकरं सन्तोषं वदन्ति ते, परन्तु अप्रियस्य वक्ता ये अप्रियं वदन्ति पुनः पथ्यं वदन्ति। पथ्यम् इत्युक्ते यत् अस्माकं लाभदायकम् इत्युक्ते श्रेयस्करं पथ्यम्, आरोग्यकरं श्रेयस्करं, तादृशवक्ता बहु दुर्लभः वदति। पुनः श्रोता च बहु दुर्लभः इति वदति। एतत् इदानीम् अस्माकं गणे एव तादृशजनाः इत्युक्ते उत्तमोत्तमजनाः अत्र सन्ति। ते श्रोतारः अपि दुर्लभाः। ते श्रोतुं न इच्छन्ति। यत्र सुखं भवति तत्रैव गन्तुम् इच्छन्ति किल। यत्किं सत्यम् अप्रियमपि श्रोतुम् इच्छन्ति। ते दुर्लभः, ते जनाः दुर्लभाः ते इत्युक्ते ते उत्तमोत्तमजनाः
बहु विरलाः इति अर्थवत्। एतत् प्रसिद्धमस्ति, तत् सुलभाः पुरुषा राजन् सततं प्रियवादिनः. That is easy, you can find it easily. The pleasant speaking people, you will find it easily. But unpleasant, but what is good for you, those are difficult to find. Even the speakers nor the listeners. You can't find, because nobody wants to listen to that. And even those who have the courage to speak. So in the case of speaking, that courage is required. Because it is unpleasant, how can I speak it? You need to have the courage. Shrota, the one who wants to listen also, that also one has to graduate from ordinary life also. So it is a very powerful shloka. So Sulabhaha Purusha Rajan Satatam Priyavadinaha Apriyasya cha Patyasya Vakta Shrota cha Durlabaha Apriyani api Patyani ye Vadanti Nrunamiha Te eva Suhridha Proktaha Anye Syuhu Namadharakaha. The real friends are who speak Apriyani api Patyani. Even though it is beneficial, even though it is unpleasant, they still speak it. Because that is what friends do, he says. Vadanti nrunamiha te eva suhrudaha mitrani proktaha. They were called as puttani. Anye kevalam namadharakaha. They just have names. So this is a very good both are good shloka. So we can study together. Skripya anuvadantu. Sulabhaha purusha rajan सुलभाः पुरुषा राजन् राजन् सततं प्रियवादिनः सततं प्रियवादिनः अप्रियस्य च पथ्यस्य अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः वक्ता श्रोता च दुर्लभः अप्रियाण्यपि पथ्यानि अप्रियाणि अपि पथ्यानि ये वदन्ति नृणामिह ये वदन्ति नृणामिह तेव सुहृदः प्रोक्ताः एव सुहृदः प्रोक्ताः अन्ये स्युर्नामधारकाः अन्येषु नामधारकाः पुनः पठामः सुलभाः पुरुषा राजन् सुलभाः पुरुषा सततं प्रियवादिनः सततं प्रियवादिनः अप्रियस्य च पथ्यस्य अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः वक्ता श्रोता च दुर्लभः अप्रियाण्यपि पथ्यानि अप्रियाण्यपि पथ्यानि ये वदन्ति नृणामिह ये वदन्ति नृणामिह तेव सुहृदः प्रोक्ताः एव सुहृदः प्रोक्ताः अन्ये स्युर्नामधारकाः अन्येषु नामधारकाः अथ एवं जल्पताम् इत्युक्ते एतेषां त्रयाणाम् इत्युक्ते मन्तरकः हिरण्यः लघुपतनकः मित्राणाम् एतेषां मित्राणां जल्पतां तेषाम् एवं जल्पताम् अथ किम् अभवत् चित्राङ्गः नाम हरिणः भवन्तः जानन्ति मृगः हरिणस्य नाम अस्ति चित्राङ्गः लुब्धकत्रासितः लुब्धकः इत्युक्ते व्याधः लुब्धकः किं करोति बाणेन प्रहर्तुम् इच्छति किल हरिणं तेन लुब्धकेन त्रासितः भवति इत्युक्ते भयभीतः भवति एषः हरिणः तस्य नाम चित्राङ्गः कथं तस्य वर्णनं पश्यतु विष्णुशर्मा कथे लुब्धकत्रासितः चित्राङ्गो नाम हरिणः इदानीं वयमपि संस्कृतं लिखामः वदामश्चेत् पञ्चतन्त्रपठनानन्तरम् अतीव साधु भवति अस्माकं भावप्रकटनं लुब्धकत्रासितः किं करोति तस्मिन्नेव सरसि प्रविष्टः यत्र सरः भवति तस्य समीपे एव एतेषां जल्पतां तत्र स्थितिः भवति किल एतेषां समीपे एव सरः भवति किल तस्मिन्नेव सरसि प्रविष्टः कः प्रविष्टः हरिणस्य नाम किं चित्राङ्गः किमर्थं प्रविष्टः सरसि जलाशये लुब्धकत्रासितः लुब्धकेन भयभीतः तस्मिन्नेव सरसि प्रविष्टः हरिणः
अथ आयान्तं ससम्भ्रमं हरिणं चित्रांगम् आयान्तं ससम्भ्रमम् इत्युक्ते शान्तचित्तः नास्ति किल, सम्भ्रमचित्तः अस्ति, ससम्भ्रमं सम्भ्रमेण सह चित्तं भवति। भयभीतचित्तं शान्तं न भवति किल, ससम्भ्रमं भवति। तत् अवलोक्य सम्भ्रमम् आथ आयान्तम् अवलोक्य दृष्ट्वा लघुपतनकः किं करोति, ते सर्वेपि भयभीताः भवन्ति किल, सस् पार्श्वे सम्भ्रमं भयभीतं दृष्ट्वा झटिति लघुपतनकः अपि वृक्षमारूढः, वृक्षम् उपरि आरूढः भवति लघुपतनकः। यत्र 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 स्थानं भयरहितं भवति, स्थानं यत्र व्याधाः गन्तुम् आगन्तुं न शक्नुवन्ति, ग्रहीतुं न शक्नुवन्ति। पुनः हिरण्यकः किं करोति, निकटवर्तिनं शरस्तम्भं प्रविष्टः। हिरण्यकः कुत्र प्रविष्टः, शरस्तम्भम् इत्युक्ते शरवणकुञ्जम् इति एकम् अन्यस्मिन् पुस्तके अस्ति, शरवणकुञ्जं। शरवणं शरम् इत्युक्ते विशेष तृणम् इत्युक्ते बहु बहु उन्नतं तत् तृणं प्ररोहति। तृणानि यत्र उन्नतानि प्ररोहन्ति तत्र किं भवति, गुल्मः भवति, गुच्छं भवति, तृणां गुच्छानि गुच्छानि भवन्ति तत्र। तत्र यदि किञ्चित् मूषिका वा अथवा किमपि जन्तुः, लघुजन्तुः, शशकः वा गच्छति चेत् न दृश्यते। यत्र न दृश्यते आच्छादनं भवति, प्रच्छादनं भवति, तत्र शरगुल्मस्तम्भं गुच्छं कुञ्जं शरकुञ्जं स्तम्भं तत्र प्रविष्टः हिरण्यकः। निकटवर्तिनम् इत्युक्ते समीपस्थितं, निकटवर्तिनम् इत्युक्ते समीपस्थितं शरस्तम्भं प्रविष्टः हिरण्यकः मूषकः। मन्त्रकः कुत्र गच्छति, सलिलाशयम् आस्थितः इत्युक्ते झटिति सलिलमेव सलिले गच्छति, जले सलिलाशयम् इत्युक्ते जलाशयमेव आस्थितः, तत्रैव आस्थितः। अथ सो लघुपतनकः मृगं सम्यक् परिज्ञाय, सम्यक् दृष्ट्वा, मृगं दृष्ट्वा इत्युक्ते हरिणं चित्रांगं दृष्ट्वा सम्यक् ज्ञात्वा परिज्ञाय मन्तरकम् उवाच। मन्तरकं वदति, किं वदति, एहि एहि मन्तरक इति वदति। आगच्छ आगच्छ मन्तरक इति, सखे इत्युक्ते मित्र, हे सुहृत्, हे मित्र, एहि एहि आगच्छ आगच्छ इति लघुपतनकः मन्तरकं वदति। मृगः अयं तृषार्तः इति वदति, इत्युक्ते पिपासार्थमेव आगच्छति इति वदति। मृगः अयं तृषार्तः अत्र समायातः सरसि प्रविष्टः। भयं किमर्थम् इति वत्, मृगः अयं तृषार्तः इत्युक्ते पिपासार्थः अत्र समायातः, अत्र आगतः, सरसि प्रविष्टः, जले प्रविष्टः, तस्य शब्दः अयं न मानुषसम्भवः। एतादृशशब्दः मानुषसम्भवः नास्ति, झटिति जले तादृशशब्दं मानुषसम्भवः नास्ति, अत्र मनुष्यः नास्ति, अतः भयं नास्ति इति वदति। तस्य शब्दः अयं न मानुषसम्भवः इति वदति। तत् श्रुत्वा मन्तरकः देशकालोचितम् आह। मन्तरकः तु देशोचितं कालोचितं परिस्थितिं सम्यक् जानाति। मन्तरकः वदति, भो लघुपतनक, भो लघुपतनक, यथा अयं मृगः दृश्यते प्रभूतम् उच्छ्वासम् उद्वहन् उद्भ्रान्त दृष्टिः अस्ति अत्र। इत्युक्ते इति प्रभूतम् उच्छ्वासं भवति, तादृश प्रभूतम् उच्छ्वासम् उद्वहन्, वहन् इत्युक्ते इत्युक्ते वहन्, तथा कुर्वन् उद्भ्रान्त दृष्टिः अस्ति अस्य। इत्युक्ते दृष्टिः अपि भ्रान्तिदृष्टिः, भयदृष्टिः अस्ति,
पृष्ठतः अपि अवलोकयति। तत् न तृषार्थः एषः, एषः केवलं पिपासार्थः न इति वदति। नूनं लुब्धकत्रासितः, लुब्धकेन एषः भयत्रासितः, भयभीतः एषः इति वदति। अस्तु, अग्रे पठामः अग्रिमसप्ताहे। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरि ओम्। नमः। धन्यवादः महोदय। धन्यवादः महोदय, बहु उत्तमम्।